यजुष्टपूर्वो न सूयतो हेममयङ्कुरङ्गः तथातिकृष्ट नौरन्दनस्य विनाशकाले विपरीतबुद्धिः कृषितो नास्ति दुर्भिक्षं जपतो नास्ति पातकं मौनेन कलकं नास्ति जागृतो वयं विद्वत्वं च रूपत्वं च नैकतुल्यं कगाचन सदेशे पूजते राजा विद्वान् सर्वत्र पूजते धर्म एवो हतो हन्ति धर्मो रक्षति रक्षितः तस्मादन्मो न मन्तव्यो मानो धर्मो प्रसवति अहिंसा परमो धर्मः पताहिंसा परन्तपः अहिंसा परमज्ञानम् अहिंसा परमाध्ययनं धर्मज्ञाय काकुच्च धर्मो विदन्तगत अन्तरन्ता विजानामि विद्यनस्य मृतस्य च शतनिष्को धनाध्यक्ष शतग्रामेण भूपतिः शताक्ष क्षत्रियो राजा शतश्लोकेन पंडितः अभिशर्णमैलङ्का नामे रोजति लक्ष्मणः जननी जन्मभूमिश्च सर्गतपि गडीय श्री